चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ भूः ॐ भुवः ॐ स्वः ॐ महः ॐ तपः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओजो क्षीरसोमृतं ब्रह्म भूर्भुवः सुवरों मम पात समस्तदुरितक्षयद्वारा परमेश्वर प्रीत्यर्थम् आदित्यादिनवग्रह देवता प्रसादसिद्ध्यर्थम् आदित्यादिनवग्रह नमस्कारान् करिष्ये। ॐ आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेना देवो याति भुवनाभिपश्यन्। अग्निं प्रोतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनां चतुष्पदामुत चतुर्पदाम् निष्कृतोऽयं यज्ञियं भागमेतुराय स्पोषाय जमानस्य सन्तु। ॐ अधिदेवता प्रत्यधिदेवता सहिताय आदित्याय नमः। ॐ आव्याय स्वसमेतु ते विश्वतः सोमवृष्णियं भवावायस्य सङ्घते वप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेषज। अग्निं च विश्वशम्भुवमापश्च विश्वभेषजीः गौरीमिमाय सलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूषी सहस्राक्षरा परमे व्योमन्। ॐ अधिदेवता प्रत्यधिदेवता सहिताय सोमाय नमः। ॐ अग्निर्मूर्धादिवः ककुत्पतिः पृथिव्यायम् अपागं रेतागं सिचिन्नति स्योना पृथिवीं भवायुक्षरा निवेशनि यच्छानः शर्म शप्रथाः क्षेत्रस्य परिणामयोगुं हितेनेव जयामसि गामश्वं पोषयित्वा सनो मृडादीदृशे। ॐ अधिदेवता प्रत्यधिदेवता सहिताय अंगारकाय नमः। उद्बुद्ध्य स्वाढ्ये प्रतिजागृह्येन भिष्टापूर्ते सगुं सृजेतामयं च पुनः कृण्वद्गुस्त्वा पितरं युवानमन्वातागुं सीत्वैतन्तुमेकम्। इदं विष्णुर्विचक्रमे त्रेधानि दले पदम् समूढमस्य पागुं सुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोष्मत्रे विष्णोस्योरसि विष्णोद्धर्वमसि वैष्णवमसि विष्णवे त्वा। ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः। ॐ बृहस्पते अतियदर्यो अर्हाद्यमद्विभाति क्रतुमज्जनेषु यद्धीदयच्च मदसट्टप्रजातस्तस्मासु नृभिनन्देहि चित्रम्। इन्द्रमरुक्व इह पाहि सोमं यथा सार्या ते अपि भस्सुतस्य तव प्रणीतिरव शूरषण्मन्ना विवासन्ति कवयस्तु यज्ञाः। ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो भेन आवः स बुद्धिया उपमा अस्य विष्टासश्च योनिनः
सहिताय राहवे नमः। ॐ केतुं कृण्वन्न केतवे पेशो मर्या अपेशसे शमसद्भिरजायताः ब्रह्मा देवानां पदवी कवीनां ऋषिर्विप्राणां महिषो मृगाणां श्येनो रुद्रान् आगुस्वति निर्वनान् आगुं सोमः पवित्रमत्येतिरे वन्न सचित्रचित्रं चितयन्तमस्मे चित्रक्षत्रचित्रनमम्बयोधाम् चन्द्रं रयिं गुरुवीरं बृहन्तं चन्द्रचन्द्राधिगृणते युगस्व। ॐ